पसंत्यात्मकारणात् याद करोषि हृदय सनासि अजुहोषि ददासि यत्तपन्तसि कुन्तेः तद्गुरुष्योर्मदर्पणम् अहं विश्वानरो भूत्वा प्राणिना देहमाश्रितं प्राण समायुक्त पश्याम्यनं चतुर्विधम् ओम सहना भवस्तु सहनो भुनस्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु महावेद्विषावहै ओम शांति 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 नमः पार्वतीपति हर हर महादेव। ભાઈઓ બધાય ભગવાનનો પ્રસાદ છે, આપણે જમવાનું પૂરતી પણ કોઈના ભાણામાં હેઠું ન હોવું જોઈએ, પ્રસાદ છે।